वसुः शम्नः करत्यर्वते सुगं मेषाय मेष्ये नृभ्यो नारिभ्यो गवे अस्मे सोमश्रियमधिनिदेहि शतस्य नृणां महिश्रवस्तु विनृम्णम् मानः सोमपरिबाधो मारातयोजुहुरन्त आन इन्द्रो वाजे भज अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषयोऽयं शिवाभिमर्षणः अयं मातायं पितायं जीवादुरागमत इदं तव प्रसर्पणं सुबन्धवेहि निरीहि अर्हन् बिभर्षि सायक निधन्वार्हन् निष्कं यजतं विश्वरूपम् अर्हन् निदं दयसे विश्वमभवं न वा भोजीयो रुद्रत्वदस्ति।